तमास्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। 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 तमास्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमस्ताय
दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे
दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय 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 दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे
दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय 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 दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे
दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय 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 दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे
दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान्यत्नमस्ताय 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 दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे
दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमस्ताय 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 दुःखक्षयकरो भव।